द्विचत्वारिंशः सर्गः सर्गं 42 किङ्करवधः। ततः पक्षिनिनादेन वृक्षभङ्गस्वनेन च बभूवुस्त्राससम्भ्रान्ताः सर्वे लङ्कानिवासिनः। विद्रुताश्च भयत्रस्ता विनेदुर्मृगपक्षिणः। रक्षसाञ्च निमित्तानि क्रूराणि प्रतिपेदिरे। ततो गतायां निद्रायां राक्षस्यो विकृताननाः तद्वनं ददृशुर्भग्नं तं च वीरं महाकपिं। सता दृष्ट्वा महाबाहुः महासत्त्वो महाबलः चकार सुमहद्रूपं राक्षसीनां भयावहम्। ततस्तं गिरिसङ्काशम् अतिकायं महाबलं राक्षस्यो वानरं दृष्ट्वा पप्रच्छुर्जनकात्मजम्। कोऽयं कस्य कुतो वायं किन्निमित्तमिहागतः कथं त्वया सहानेन संवादः कृत इत्युत। आचक्ष्वनो विशालाक्षी मा भूते सुभगे भयं संवादमसितापाङ्गे त्वया किं कृतवानयम्। अथाब्रवीत् तदा साध्वी सीता सर्वाङ्गसुन्दरी रक्षसां भीमरूपाणां विज्ञाने मम का गतिः। यूयमेवाभिजानीत योऽयं यद्वा करिष्यति अहिरेव ह्यहेः पादान् विजानाति न संशयः। अहमप्यस्य भीतास्मि नैनं जानामि कोऽन्वयं वेद्मि राक्षसमेवैनं कामरूपिणमागतम्। वैदेह्या वचनं श्रुत्वा राक्षस्यो विधृतादिशः स्थिताः काश्चित् कदाः काश्चित् रावणाय निवेदितुम्। रावणस्य समीपे तु राक्षस्यो विकृताननाः विरूपं वानरं भीमम् आख्यातुमुपचक्रमुः। अशोकवनिका मध्ये राजन् भीमवपुः कपिः सीतया कृतसंवादः तिष्ठत्यमितविक्रमः। न च तं जानकी सीता हरिं हरिणलोचना अस्माभिर्बहुधा पृष्टा निवेदयितुमिच्छति। वासवस्य भवेद्दूतो दूतो वैश्रवणस्य वा प्रेषितो वापि रामेण सीतान्वेषणकाङ्क्षया। तेन त्वद्भुतरूपेण यत्तत्तव मनोहरं नानामृगगणाकीर्णं प्रमृष्टं प्रमदावनं। न तत्र कश्चिदुद्देशो यस्तेन न विनाशितः। यत्र सा जानकी सीता स तेन न विनाशितः। जानकी रक्षणार्थं वा श्रमात् वा नोपलभ्यते अथवा कः श्रमस्तस्य सैव तेनाभिरक्षिता। चारुपल्लवपुष्पाढ्यं यं सीता स्वयमास्थिता प्रवृद्धः शिंशुपावृक्षः स च तेनाभिरक्षितः। तस्योग्ररूपस्योग्रत्वं दण्डमाज्ञातुमर्हसि। सीता सम्भाषिता येन तद्वनं च विनाशितं। मनः परिगृहीतां तां तव रक्षो गणेश्वर। कः सीतामभिभाषेत यो न स्यात्यक्तजीवितः। राक्षसीनां वचः श्रुत्वा रावणो राक्षसेश्वरः हुताग्निरिव जज्ज्वाल कोपसंवर्तिते क्षणः। तस्य क्रुद्धस्य नेत्राभ्यां प्राप तन्नास्रबिन्दवः दीप्ताभ्यामिव दीपाभ्यां सार्चिषस्नेहबिन्दवः। आत्मनः सदृशान् शूरान् किङ्करान् नाम राक्षसान् व्याधिदेशमहातेजा निग्रहार्थं हनूमतः। तेषामशीतिसाहस्रं किङ्कराणां तरस्विनां निर्ययोर्भवनात् तस्मात् कूटमुद्गरपाणयः। महोदरा महादंष्ट्रा घोररूपा महाबलाः युद्धाभिमनसः सर्वे हनुमद्ग्रहणोन्मुखाः। ते कबीन्द्रं समासाद्य तोरणस्थमवस्थितम् अभिपेतुर्महावेगाः पतङ्गा इव पावकम्। ते गदाभिर्विचित्राभिः परिगैः काञ्चनाङ्गदैः आजग्नोर्वानरश्रेष्ठं शरैश्चादित्यसन्निभैः। मुद्गरैः पट्टसैः शूलैः प्रासतोमरशक्तिभिः
परिवार्य हनूमन्तम् सहसा तस्तुरग्रतः। हनुमानपि तेजस्वी श्रीमान् पर्वतसन्निभः। क्षितावाविध्यलाङ्गूलम् ननाद च महास्वनम्। स भूत्वा सुमहाकायो हनुमान् मारुतात्मजः। दृष्टमास्फोटयामास लङ्काम् शब्देन पूरयन्। तस्या स्फोटितशब्देन महता सानुनादिना पेतुर्विहङ्गा गगनात् उच्चैश्चेदमघोषयत्। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः। राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः। हनुमान् शत्रुसैन्यानाम् निहन्ता मारुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। अर्धयित्वा पुरीं लङ्काम् अभिवाद्य च मैथिलीम्। समृद्धार्तो गमिष्यामि मिषताम् सर्वरक्षसाम्। तस्य सन्नादशब्देन ते भवन् भयशङ्किताः। ददृशुश्च हनूमन्तम् सन्ध्यामेघमिवोन्नतम्। स्वामि सन्देशनिःशङ्काः ततस्ते राक्षसाः कपिम्। चित्रैः प्रहरणैर्भीमैः अभिपेतुस्ततस्ततः। सतैः परिवृतः शूरैः सर्वतः स महाबलः। आससादाय सम्भीमम् परिघम् तोरणाश्रितम्। सतम् परिघमादाय जघानरजनीचरान्। सपन्नगमिवादाय स्फुरन्तम् विनतासुतः। विचचाराम्बरे वीरः परिगृह्य च मारुतिः। सूदयामास वज्रेण दैत्यानिव सहस्रदृक्। सहत्वा राक्षसान् वीरान् किङ्करान् मारुतात्मजः। युद्धकाङ्क्षी पुनर्वीरः तोरणम् समुपाश्रितः। ततस्तस्माद्भयान्मुक्ताः कतिचित्तत्र राक्षसाः। निहतान् किङ्करान् सर्वान् रावणाय न्यवेदयन्। स राक्षसानाम् निहतम् महद्बलम् निशम्य राजा परिवृत्तलोचनः। समादिदेशा प्रतिमम् पराक्रमे प्रहस्तपुत्रम् समरे सुदुर्जयम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 24 सर्गः।